श्रीमद्वाग्भट विरचितम् अष्टाङ्गहृदयं सूत्रस्थानं रोकानुत्पादनीयम् अध्यायः। श्लोकः शोष अङ्गसादबाधिर्य सम्मोह भ्रमहृद्गदः तूष्णाय निग्रह तत्र शीतः सर्वो विदिहितः। समासः शोषः च अङ्गसादः च बाधिर्यं च सम्मोहः च भ्रमः च हृद्गदः च। शोषो मुख शोषः अङ्गवैकल्यम् अङ्गसादः चक्ररूढस्येव भ्रमणं भ्रमः। संधि निग्रहात् प्लस तत्र निग्रहात् तत्र संयोग संधि। सर्वः प्लस विधि सर्वोद्विधि विसर्ग संधि। विधिः प्लस हितः विदिदितः विसर्ग संधि। संधि इंसर्ट समास। शोष प्लस अंगाद सवर्ण दीर्घ संधि। हृद प्लस गदः संयोग संधि। अंतर्लिंग विभक्ति वचनानां शोष अंगसाद बाधिर्य सम्मोह भ्रम हृद्गदः। अकारांत पुंलिंग प्रथमा विभक्ति प्रथमा बहुवचन। शोषः अकारांत पुंलिंग एकवचनं प्रथमा विभक्ति। अंगसाद अकारांत पुंलिंग एकवचनं प्रथमा विभक्ति। बाधिर्यम् अकारांत नपुंसकलिंगम एकवचनं प्रथमा विभक्ति। सम्मोहम् अकारांत नपुंसकलिंगम एकवचनं प्रथमा विभक्ति। हृद्गदः अकारांत पुंलिंग एकवचनं प्रथमा विभक्ति। तूष्णाय षष्ठी एकवचनम अकारांत स्त्रीलिंग। निग्रहत् पंचमी एकवचनम अकारांत नपुंसकलिंगम। शीतः प्रथमा विभक्ति एकवचनम अकारांत पुंलिंगः। सर्वः प्रथमा विभक्ति एकवचनम अकारांत पुंलिंगः। विधिः प्रथमा विभक्ति एकवचनम इकारांत स्त्रीलिंगः। हितः प्रथमा विभक्ति एकवचनम अकारांत पुंलिंगः। पदार्थ शोषः ड्राइनेस। अंगसादः बॉडी पेन। बाधिर्यम डेफनेस। सम्मोह अनकॉन्शियसनेस। भ्रमः गिड्डीनेस। हृद्गदः एपिगैस्ट्रियम डिस्ट्रेस। तृष्णाय थर्स्ट। निग्रहात् फ्रॉम सप्रेशन। तत्र देयर। शीतः कूल। सर्वः ऑल। विधिः ट्रीटमेंट। अन्वय तूष्णाय निग्रहात् शोष अंगसाद बाधिर्यं सम्मोह भ्रम हृद्गदः भवन्ति। तत्र सर्वः शीतः विधिः हितः भवति। अर्थ suppression of a thirst causes shosha dehydration. Angasada body fatigue. Badhiryam deafness. Sammoha unconsciousness. Brahma giddiness. And Hrudroga epigastrium distress, which can be overcome by employing food and regimen which are cool in nature. Dhanyavad.